या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रुतारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दृष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमस्तस्मै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु ध्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गदारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी मुक्तिमुक्तिप्रदायिनी मन्त्रमुच्चे सा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आदिशक्ति महेश्वरी युगजे युगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहालज्जे महाशक्ति नमोऽस्तुते। महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थे देवी परब्रह्मस्वरूपिणी परमेश्वरी जगन्माता महालक्ष्मी नमोऽस्तुते। महालक्ष्मी स्तोत्रं यः पठेन्भक्तिमान् नरः सर्वसिद्धिमाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापापविनाशनं त्रिकालं यः पठेन् नित्यं धनधान्यसमन्वय त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मी पठेन् नित्यं प्रसन्ना वरदा शुभाम्। ॐ प्रकृत्यै नमः। ॐ विकृत्यै नमः। ॐ विद्यायै नमः। ॐ सर्वभूतहितप्रदायै नमः। ॐ श्रद्धायै नमः। ॐ विभूत्यै नमः। ॐ सुरभ्यै नमः। ॐ परमात्मिकायै नमः। ॐ वाशे नमः। ॐ पद्मालयायै नमः। ॐ पद्मायै नमः। ॐ सुषये नमः। ॐ सुखायै नमः। ॐ सुखायै नमः। ॐ सुखायै नमः। ॐ धन्यायै नमः। ॐ हिरण्मय्यै नमः। ॐ लक्ष्म्यै नमः। ॐ ईक्षभुषाय नमः। ॐ विभावर्यै नमः। ॐ आदित्यै नमः। ॐ दित्यै नमः। ॐ दीप्ताय नमः। ॐ वसुधाय नमः। ॐ वसुधारिण्यै नमः। ॐ कमलाय नमः। ॐ कान्ताय नमः। ॐ कामाक्ष्यै नमः। ॐ क्रोधसंभाय नमः। ॐ अनुग्रहप्रदाय नमः। ॐ बुद्ध्यै नमः। ॐ अनकाय नमः। ॐ हरिवल्लभाय नमः। ॐ अशोकाय नमः। ॐ अमृताय नमः। ॐ दीप्ताय नमः। ॐ लोकशोकविनाशिन्यै नमः। ॐ धर्मनिलयाय नमः। ॐ कर्णाय नमः। ॐ लोकमात्यै नमः। ॐ पद्मप्रियाय नमः। ॐ पद्महस्ताय नमः। ॐ पद्माक्ष्यै नमः। ॐ पद्मसुन्दर्यै नमः। ॐ पद्मोद्भवाय नमः। ॐ पद्ममुख्यै नमः। ॐ पद्मनाभप्रियाय नमः। ॐ रमायै नमः। ॐ पद्ममालाधराय नमः। ॐ देव्यै नमः। ॐ पद्मिन्यै नमः। ॐ पद्मकन्यै नमः। ॐ पुण्यगन्धाय नमः। ॐ शुभ्रसन्नाय नमः। ஓம் பிரசாதாவிமுக்தியை நம. ஓம் பிரபாயை நம. ஓம் சந்தவதனாயை நம. ஓம் சந்தார்க்கை நம. ஓம் சந்தசகோதர்யை நம. ஓம் சதுபுஜாய நம. ஓம் சந்தரூபாய நம. ஓம் இந்தாய நம. ஓம் இந்துசீதாலயை நம. ஓம் ஆஹ்லாதஜனன்யை நம. ஓம் புஷ்யை நம. ஓம் சிவாயை நம. ஓம் சிவகர்யை நம. ஓம் சத்யை நம. ஓம் விமலாயை நம. ஓம் விஸ்வஜனன்யை நம. ஓம் துஷ்யை நம. ஓம் தாரித்ய நாசினியை நம. ஓம் பிரிபுஷ்கன்யை நம. ஓம் சாந்தாய நம. ஓம் சுக்லசாம்யாயை நம. ஓம் பராயை நம. ஓம் சுக்லசாம் பராயை நம. ஓம் ஸ்ரீயை நம. ஓம் பாஸ்கரியை நம. ஓம் பில்வநடையாய நம. ஓம் பரரோகாயை நம. ஓம் யசஸ்வின்யை நம. ஓம் சுந்தராசி நம. ஓம் உதாரங்காய நம. ஓம் அரியை நம. ஓம் ஹேமவாலின்யை நம. ஓம் தனதான்யகரியை நம. ஓம் சித்தியை நம. ஓம் சஜ்ஜைன சம்யாயை நம. ஓம் சுபப்பிரதாயை நம. ஓம் ரிபோர்ம கர்ம நந்தாயை நம. ஓம் வரலட்சுமி நம. ஓம் சுப்பிரதாயை நம. ஓம் சுபாதாயை நம. ஓம் சுபாயை நம. ஓம் இஹயப்பிரகாராய நம. ஓம் சமுத்திரஜனாய நம. ஓம் ஜெய நம. ஓம் மங்களாதேவி நம. ஓம் விஸ்வமச்ச நாஸ்திதாய நம. ஓம் விஸ்வபந்தியை நம. ஓம் பிரசன்னாட்சியை நம. ஓம் நாராயணசனச்சாய நம. ஓம் தாரித்யம் சித்தியை நம. ஓம் தேவியை நம. ஓம் சர்வோபக்த வாரிணியை நம. ஓம் நவதுர்காய நம. ஓம் மகாகாளி நம. ஓம் பிரம்ம விஷ்ணு சிவாதிகாய நம. ஓம் திகாலஞான சம்பன்னாய நம. ஓம் புவனேஸ்வரியை நம. ஸ்ரீ மகாலட்சுமி அஷ்டோத்தர சஹஸ்ரநாமாவளி சம்பூர்ணம்.